अथ स्वधास्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रम् यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतुरसि स्वधात्मानां कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका सावात् गोलोकाद् विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरां वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधयासुरा। तस्या शापेन सा ध्वस्ता गोलोका विश्वमागता। कृष्णालिङ्गन पुण्येन सम्भूद्वहनिकामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीलाभिविधा गोपी पुरासीद्राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तथात्सावात् गोलोका विश्वमागता। कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रस्था सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येव मुक्ता सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थो च सहसा सद्यः स्वधा सा बभूवः। तदा पितृभ्यः प्रददतु तामेव कमलाननं। तां सम्प्राप्य ययुस्ते स पितरस्य प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नाता सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रम् यः शृणोति समाहितः
लभेत् साधशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यां यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतैर्जातीनां गृहीणां वृद्धहेतवे नित्या नित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी धृतुरसि स्वधात्मानां कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका सावात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरां वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधयासुरा तस्या शापेन सा ध्वस्ता गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सम्भूद्वहनिकामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् सा सुशीलाभिविधा गोपी पुरासीद्राधिकार्षकी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ताशा च तदाच्छावात् गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतो दक्षा प्रस्था सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया इत्येव मुक्ता सा ब्रह्मा ब्रह्मलोके च संसदि तस्थो च सहसा सद्यः स्वधा सा बभूवः तदा पितृभ्यः प्रददतु तामेव कमलाननं तां सम्प्राप्य ययुस्ते स पितरस्य प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नाता सर्वतीर्थेषु वेदपाठफलं लभेत् ब्रह्मोवाच सदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् साधशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यां यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे
सम्प्रीतैर्जातीनां गृहीणां वृद्धहितवे नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलयितव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी धृतुरसि स्वधात्मानां कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका सावात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरां वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधयासुरा तस्या शापेन सा ध्वस्ता गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सम्भूद्वहनिकामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् सा सुशीलाभिविदा गोपी पुरासीद्राधिकार्षकी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तथाच्छावात् गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतो दक्षा प्रस्था सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया इत्येव मुक्ता सा ब्रह्मा ब्रह्मलोके च संसदि तस्थो च सहसा सद्यः स्वधा सा बभूवः तदा पितृभ्यः प्रददतु तामेव कमलाननं तां सम्प्राप्य ययुस्ते स पितरस्य प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नाता सर्वतीर्थेषु वेदपाठफलं लभेत् ब्रह्मोवाच सदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतैर्जातीनां गृहीणां वृद्धहेतवे नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलयितव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी धृतुरसि स्वधात्मानां
कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका सावात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरां वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधयासुरा तस्या शापेन सा ध्वस्ता गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सम्भूद्वहनि कामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् सा सुशीलाभिविदा गोपी पुरासीद्राधिकार्षकी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तदाच्छावात् गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतो दक्षा प्रस्था सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया इत्येव मुक्ता सा ब्रह्मा ब्रह्मलोके च संसदि तस्थो च सहसा सद्यः स्वधा सा बभूवः तदा पितृभ्यः प्रददतु तामेव कमलाननं तां सम्प्राप्य ययुस्ते स पितरस्य प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नाता सर्वतीर्थेषु वेदपाठफलं लभेत् ब्रह्मोवाच सदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धहेतवे नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासी त्वं स्वधा गोपी गोलोके राधिका सखी धृतुरसि स्वधात्मानां कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका सावात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतो स्वयं कृष्णमाह
तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरां वसन्ते रासमण्डले प्रमत्तासुरते श्लिष्टा दृष्टा साराधयासुरा तस्या शापेन साध्वस्ता गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सम्भूद्वहनिकामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् सा सुशीलाभिविदा गोपी पुरा शीद्राधिकारसखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ताशा च तदात्सावात् गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतो दक्षा प्रस्था सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया इत्येव मुक्ता सा ब्रह्मा ब्रह्मलोके च संसदि तस्थो च सहसा सद्यः स्वधा सा बभूवः तदा पितृभ्यः प्रददतु तामेव कमलाननं तां सम्प्राप्य ययुस्ते स पितरस्य प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नाता सर्वतीर्थेषु वेदपाठफलं लभेत् ब्रह्मोवाच सदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धहेतवे नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासी त्वं स्वधा गोपी गोलोके राधिका सखी धृतुरसि स्वधात्मानां कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका सावात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरा शीद्राधिका सखी रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरां वसन्ते रासमण्डले प्रमत्तासुरते श्लिष्टा दृष्टा साराधयासुरा तस्या शापेन साध्वस्ता गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सम्भूद्वहनिकामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात्
सा सुशीलाभिविदा गोपी पुरासीद्राधिकारसखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ताशा च तदात्सावात् गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतो दक्षा प्रस्था सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया इत्येव मुक्ता सा ब्रह्मा ब्रह्मलोके च संसदि तस्थो च सहसा सद्यः स्वधा सा बभूवः तदा पितृभ्यः प्रददतु तामेव कमलाननं तां सम्प्राप्य ययुस्ते स पितरस्य प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नाता सर्वतीर्थेषु वेदपाठफलं लभेत् ब्रह्मोवाच सदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतैर्जातीनां गृहीणां वृद्धहेतवे नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासी त्वं स्वधा गोपी गोलोके राधिका सखी धृतुरसि स्वधात्मानां कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका सावात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरां वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा साराधयासुरा तस्या शापेन साध्वस्ता गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सम्भूद्वहनिकामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् सा सुशीलाभिविदा गोपी पुरासीद्राधिकारसखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ताशा च तदात्सावात् गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतो दक्षा प्रस्था सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवुस्तिस्रो वै
स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया इत्येव मुक्ता स ब्रह्मा ब्रह्मलोके च संसदि तस्थो च सहसा सद्यः स्वधा सा बभूवः तदा पितृभ्यः प्रददतु तामेव कमलाननं तां सम्प्राप्य ययुस्ते स पितरस्य प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नाता सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच सदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धहेतवे नित्या नित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी धृतुरसि स्वधात्मानां कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका सावात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरां वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधयासुरा तस्या शापेन सा ध्वस्ता गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सम्भूद्वहनि कामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् सा सुशीलाभिविधा गोपी पुरासीद्राधिकार्षकी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तथाच्छावात् गोलोका विश्वमागता कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतो दक्षा प्रस्था सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया इत्येव मुक्ता सा ब्रह्मा ब्रह्मलोके च संसदि तस्थो च सहसा सद्यः स्वधा सा बभूवः तदा पितृभ्यः प्रददतु तामेव कमलाननं तां सम्प्राप्य ययुस्ते स पितरस्य प्रहर्षिता स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः
सस्नाता सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच सदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतुरसि स्वधात्मानां कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका सावात् गोलोकाद् विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरां वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधयासुरा। तस्या शापेन सा ध्वस्ता गोलोका विश्वमागता। कृष्णालिङ्गन पुण्येन सम्भूद्वहनिकामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीलाभिविधा गोपी पुरासीद्राधिकासखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तदाच्छावात् गोलोका विश्वमागता। कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रस्था सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येव मुक्ता सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थो च सहसा सद्यः स्वधा सा बभूवः। तदा पितृभ्यः प्रददतु तामेव कमलाननं। तां सम्प्राप्य ययुस्ते स पितरस्य प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नाता सर्वतीर्थेषु वेदपाठफलं लभेत्। ब्रह्मोवाच सदोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः
लभेत् साधशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यां यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धहेतवे। नित्या नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतुरसि स्वधात्मानां कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सावात् गोलोकाद् विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी। रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरां वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधयासुरा। तस्या शापेन सा ध्वस्ता गोलोका विश्वमागता। कृष्णालिङ्गन पुण्येन सम्भूद्वहनिकामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीलाभिविदा गोपी पुरासीद्राधिकार्षकी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तथाच्छावात् गोलोका विश्वमागता। कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रस्था सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येव मुक्ता सा ब्रह्मा ब्रह्मलोके च संसदि। तस्थो च सहसा सद्यः स्वधा सा बभूवः। तदा पितृभ्यः प्रददतु तामेव कमलाननं। तां सम्प्राप्य ययुस्ते स पितरस्य प्रहर्षिता। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः। स स्नाता सर्वतीर्थेषु वेदपाठफलं लभेत्।